ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರ ನಮ್ಮ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸಾಬಾ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಓಂ ಶ್ರೀ ನಮಃ ಓಂ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾ ನಮಃ ಓಂ ನಮಃ ಓಂ ಶೇಷಶಾಯ ನಮಃ ॐ गोदावरी तटशिलदिवासिने नमः ॐ भक्तरुदालयाय नमः ॐ सर्वरुन्निलयाय नमः ॐ भूतवासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालतीताय नमः ॐ कालाय नमः ॐ कालदर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ सर्वाधाराय नमः ॐ भक्तावनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ रुद्धिसिद्धिदाय नमः ॐ पुत्रमित्रकलत्रबन्धुधाय नमः ॐ योगक्षेमवराय नमः ॐ आपद्बान्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तितपःस्वर्गापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिने नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगत्पित्रे नमः ॐ भक्तानां मातृधातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपराधीनाय नमः ॐ भक्तानुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमदाय नमः ॐ संशयहृदयदौर्बल्यपापकर्मवासनाक्षयकराय नमः ॐ हृदयग्रन्थिभेदकाय नमः ॐ कर्मध्वंसिने नमः ॐ शुद्धसत्त्वस्थिताय नमः ॐ गुणातीतगुणात्मने नमः ॐ अनन्तकल्याणगुणाय नमः ॐ अमितपराक्रमाय नमः ॐ जयिने नमः ओम दुर्दशाक्षोभ्याय नम ओं अपराजिताय नम ओं त्रिलोकेश्वाघातगत नम ओं अशक्यरहताय नम ओं सर्वशक्तिमूर्त नम ऊपसुंदराय नम ओं सुलोचनाय नम ओं बहुप नम ओं अक्ताय नम ॐ अचिन्त्याय नमः ॐ सूक्ष्माय नमः ॐ सर्वान्तर्यामिने नमः ॐ मनोवागतीताय नमः ॐ प्रेममूर्तये नमः ॐ सुलभदुर्लभाय नमः ॐ असहायसहायाय नमः ॐ अनाथनाथदीनबन्धवे नमः ॐ सर्वभारभृते नमः ॐ अकर्मणे सुकर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ शगतये नमः ॐ सत्परायणाय नमः ॐ लोकनाथाय नमः ॐ पावनाघाय नमः ॐ अमृतांशवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतपश्चर्यादिसुव्रताय नमः ॐ सत्यधर्मपरायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः ॐ कामादिषड्भैरिध्वंसिने नमः ॐ अभेदानन्दानुभवप्रदाय नमः ॐ सरसर्वमतसम्मताय नमः ॐ श्रीदक्षिणामूर्तये नमः ॐ श्रीवेङ्कटेशरमणाय नमः ॐ अद्भुतानन्दचर्याय नमः ॐ प्रपन्नार्तिहराय नमः ॐ संसार सर्वदुःखक्षयकराय नमः ॐ सर्ववित् सर्वतोमुखाय नमः ॐ सर्वान्तर्भैस्थिताय नमः ॐ सर्वमङ्गलकराय नमः ॐ सर्वाभीष्टप्रदाय नमः ॐ समरससन्मार्गस्थापनाय नमः ॐ श्री समर्थसद्गुरु साईनाथाय नमः